हरिः ओं खर्जूरयुधिकास्तालपर्णैश्चैव तधेक्षवः क्षीरवृक्षाश्च खदिराश्चिञ्जा भल्लातकास्तथा कुटरुचकाः कुटजा वृक्षा बिल्ववृक्षास्तदैव च तुलसीनां एवं मल्लिकानां तथैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापी शतैर्युक्तान्येवं सन्धिधराधिपा कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः निर्यासस्राविणः सर्वे सृग्ध छायास्तरुत्तमाः नाना ऋतु भव वृक्षा नाना पक्षिसमाकुलाः नानारस्राविणीभिर्नदीभिरतिशोभिताः पारावत शुकव्रातसारिकपक्षमारुतैः हंसपक्षसमुद्भूतवातव्रातैश्चलद्रुमम् पवनपूरितं तद्वनोत्तमं सहितं हरिणीयुधैर् धावमानैरितस्ततः नृत्युर्बर्हि कदम्बस्य केकारावै सुखप्रदैः नादितं तद्वनं दिव्यं मधुस्रावि समन्ततः कांसशालादुत्तरे तु ताम्रशालः प्रकीर्तितः चतुरस्रसमाकार उन्नत्या सप्तयो जनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषां तरूणां पुष्पाणि काञ्चनाभानि भूमिपा पत्राणि कांचनाभानि रत्न बीज फलानि च दशयोजन योजन गंधो हि प्रसर्पति समंततः तद्वनम रक्षितं राजन् वसन्ते नतु नानिशं पुष्प सिंहासनासीन पुष्प छत्र विराजितः पुष्प भूषा पुष्पा नव विघूर्णितः मधुश्रीरुमाधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीड तस्मिरवदने सुमस्तवककन्दुकैः अतीव रम्यं विपिनं मधुस्राविसमन्ततः दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं तामीकामप्रवर्धनं ताम्रशालादुत्तरत्राशीसशालः प्रकीर्तितः समुच्राया स्मृतोऽप्यस्य सप्तयोजन, जनसङ्ख्यया सन्तानवाटिका बभ्यु सालयोस्तु द्वयोर्नृपा दशयोजनगन्धस्तु प्रसूनानां समं ततः हिरण्याभानि कुसुमान्युत्फुल्लानि निरन्तरम् अमृतद्रवसंयुक्तफलानि मधुराणि च ग्रीष्मर्तुर्नायकस्तस्या वाटिकाया नृपोत्तम शुक्रश्री च शुचिश्री सद्वे भार्ये तस्य सम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नाना, नाना देवैः समन्वितः विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारोषोभितो राजञ्चितलाम्बुनिषेविभिः सीससालादुत्तरत्राप्यरकूटपयः शुभः प्राकारो वर्तते राजन्मुनियोजनदैर्घ्यवान् हरिचन्दनवृक्षाणां मध्ये तयो स्मृता सालयोरधिनाथस्तु वर्षर्तुर्वेगवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवच स्मृतः